श्रीगणाधिपतये नमः। श्रीसरस्वत्यै नमः। श्रीगुरुभ्यो नमः। श्रीवेदपुरुषाय नमः। श्रीमद्योगीश्वर्याज्ञवल्क्याय नमः। श्रीसवित्रे सूर्यनारायणाय नमः। वक्रतुण्डमहाकाय सूर्यकोटिसमप्रभ निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। गणनाथ सरस्वती रविशुक्रबृहस्पतीन् पञ्चैतान् संस्मरेन्नित्यं वेदवाणीं प्रवर्तयेत्। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरः गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। ओङ्कारः प्रौढमूलः क्रमपदसहितश्छन्दविस्तीर्णशाखः ऋक्पत्रः सामपुष्पो यजुरधिकपलोऽथर्वगन्धं दधानः यज्ञच्छाया समेतो द्विजमधुपगणैः सेव्यमानः प्रभाते मध्ये सायं त्रिकालौ सुचरितचरितः पातु वो वेदवृक्षः। या कुन्देन्दुतुषारहारधवला या शुभ्रवस्त्रावृता या वीणावरदण्डमण्डितकरा या श्वेतपद्मासना या ब्रह्माच्युतशङ्करः प्रभृतिभिर्देवैः सदा वन्दिता सा मां पातु सरस्वती भगवती निःशेषजाड्यापहा। वन्देऽहं मङ्गलात्मानं भास्वन्तं वेदविग्रहं याज्ञवल्क्यं मुनिश्रेष्ठं जिष्णुं हरिहरप्रभं जितेन्द्रियं जितक्रोधं सदा ध्यानपरायणम् आनन्दनिलयं वन्दे योगानन्दं मुनीश्वरम्। एवं द्वादशनामानि त्रिसन्ध्येयः पठेन्नरः योगीश्वरप्रसादेन विद्यावान् धनवान् भवेत्। हरिः ॐ। भूर्भुवः स्वः। हरिः ॐ। देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददेनार्जसीदमहग्गु रक्षसाङ्ग्रीवा अपि क्रेन्तामि जवोऽसि जवयास्मद्वेखो जवयारातीर्दिवे त्वान्तरिक्षा यत्त्वा पृथिव्यै त्वा शुन्धन्ताल्लोकाः पित्रेखदनाः पित्रेखदनमसि अग्रेणीरसि स्वावेश उन्नेत्रेणामेतस्य वित्तादधित्वा स्थास्यति देवस्त्वा सविता मध्वा नक्तु सुपिप्पलाभ्यस्त्वौखधिभ्यः द्यामग्रेणास्पृक्ष आन्तरिक्षं मध्येनाप्राह पृथिवीमुपरेणाद्रग्हिः जाते धामान्युष्मसि गमध्यै यत्र गावो भूरिशृङ्गा अयासाः अत्राह तदुरुगायस्य विष्णोः परमं पदमवभारि भूरि ब्रह्मवनित्वा क्षत्रवनिरायस्पो खवनिपर्जुहामि ब्रह्मद्रग्गुह क्षत्रन्द्रग्गुह आयुर्द्रग्गुह प्रजान्द्रग्गुह विष्णोः कर्माणि पश्यत जतो व्रतानि पस्पशे इन्द्रस्य जुज्याः सखा तद्विष्णोः परमं पदग्गु सदा पश्यन्ति सूरयाः दिवीव चक्षुराततं परिवीरसि परित्वा दैवीर्विशो व्ययन्तां परिमञ्जजमानगुरायो मनुख्याणां। दिवाः सूनुरस्ये खते पृथिव्याल्लोक आरण्यस्ते पशुः उपावीरस्युपदेवान् दैवीर्विषाः प्रागुरुषिजो वह्नितमान्न देवत्वष्टर्वसुरमहव्याते स्पदन्तां रेवतीरमध्वं बृहस्पते धारयावसूनि रेतस्य त्वा देवहविः पाशे न प्रतिमुञ्चामिधरेखामानुखाः देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् अग्निकोमाभ्याञ्जुष्टन्नियुनज्मि तद्भ्यस्त्वौषधीभ्यो नुत्वा माता मन्यतामनुपीतानुभ्राता सगर्भ्योऽनुसखा सयूथ्याः अग्निकोमाभ्यां त्वा जुष्टं प्रोक्षामि अपां पेरुरस्यापो देवीः स्वदन्तु स्वात्मन् चित्सद्देवहविः सन्ते प्राणोपाते न गच्छताग्नुसमङ्गानि जत्रैः संजज्ञपतिराशिखा घृतेनाक्तौ पशुस्त्रा येथाग्नुरेवति जजमाने प्रियन्धा विष पुरोरन्तरिक्षात् सजुर्देवे नवातेनास्य हविखस्मना जजसमस्य तन्वा भव वरेखो वरेखीयसि जज्ञे जज्ञपतिन् धाः स्वाहा देवेभ्यो देवेभ्यः स्वाहा माहिर्भूर्मा प्रेदाकुर्नमस्त आता नानर्वा प्रेहि घृतस्य कुल्या उपरेतस्य पथ्या अनु देवीरापाः शुद्धावोढ्वगुंसुपरिविष्टा देवे कुसुपरिविष्टा वयं परिवेष्टा रो भूयास्म वाचन्ते शुन्धा मिप्राणन्ते शुन्धा मिचक्षुस्ते शुन्धा मिश्रोत्रन्ते शुन्धा मीनाभिन्ते शुन्धा मेढ्रन्ते शुन्धा पायुन्ते शुन्धामि चरित्रांस्ते शुन्धामि मनस्त आप्यायतां वाक्त आप्यायतां प्राणस्त आप्यायतां चक्षुस्त आप्यायताग्श्रोत्रन्त आप्यायतां जत्ते क्रूरञ्जदास्थितं तत्त आप्यायतान्निष्ठ्यायतां तत्ते शुध्यतु शमहोभ्यः ओखधेत्राय स्वस्वधीते मयि नग् हिग्गुंसीः रक्षसां भागो सीनिरस्तग्गुं रक्ष इदमहग्गुं रक्षोभितिष्ठामीदमहग्गुं रक्षोऽवबाध इदमहग्गुं रक्षोधमन्तमो नयामि घृतेन द्यावा पृथिवी प्रोर्णुवाथां वायोऽव्यस्तो कानामग्निराज्यस्य वे स्वाहा स्वाहा कृते ऊर्ध्वनभसं ऋतं गच्छतं इदमापाः प्रवहता। वद्यञ्च मलञ्च यत यच्चाभिदुद्रोहानृतं यच्च शेते अभिगुणम् आपो मा तस्मादेन साह पवमानश्च मुञ्चतु सन्ते मनो मनसा सम्प्राणाः प्राणेन गच्छताम् रेडस्यग्निष्ट्वा श्रीणात्वा पस्त्वा समरीणन्वा तस्य त्वाध्राज्यै पूष्णो रघ्वुष्या ऊक्मणो व्यधिखत्रयुतन्द्वेखाः घृतं घृतपावानाः पिबतव्वसाम्भसापावानाः पिबतान्तरिक्षस्य हविरसि स्वाहा दिशाः प्रदिश आदिशो विदिश उद्दिशो दिग्भ्यः स्वाहा ऐन्द्राः प्राणो अङ्गे अङ्गे निदीध्यदैन्द्र उदानो अङ्गे अङ्गे निधीताः देवत्वष्टर्भूरिते सग्समे तु स लक्ष्मा यद्विघुरूपं भवाति देवत्राजन्तमवसे सखायो नुत्वा माता पितरो मदन्तु समुद्रं गच्छ स्वाहान्तरिक्षं गच्छ स्वाहा देवग्ं सवितारं गच्छ स्वाहा मित्रावरुणं गच्छ स्वाहा होरात्रे गच्छ स्वाहा छन्दाग्ंसि गच्छ स्वाहा द्यावा पृथिवी गच्छ स्वाहा यज्ञं गच्छ स्वाहा सोमं गच्छ स्वाहा दिव्यन्नभो गच्छ स्वाहाग्निं वैश्वानरं गच्छ स्वाहा मनो मे हार्दि गच्छ दिवन्ते धूमो गच्छतु स्वर्ज्योतिः पृथिवीं भस्मना प्रेण स्वाहा मापो मौखधीरेहिं धाम्नो राजंस्ततो वरुणनो मुञ्च यदाहुरग्न्या इति वरुणे तिशपामहे ततो वरुणनो मुञ्च सुमित्रियान आप ओखधयाः सन्तु दुर्मित्रियास्तस्मै सन्तु जोऽस्मान् द्वेष्टिजन् च वयं विक्माः हविक्मतिरिमा आपो हविक्मा आविवासति हविक्मान् देवो अध्वरो हविक्मा अस्तु सूर्याः अग्नेर्वोपन्नगृहस्य सदसि सा दयामीन्द्राग्न्योर्भागधेयीस्थमित्रा वरुणयोर्भागधेयीस्थविश्वे खान् देवानां भागधेयीस्थ अमूर्जा उपसूर्जेजाभिर्वा सूर्याः सह तानो हिन्वन्त्वध्वरम् हृदे त्वा मनसे त्वा दिवे त्वा सूर्याय त्वा ऊर्ध्वमिममध्वरं दिवि देवे गुहोत्राजच्छ सोमराजन् विश्वास्त्वं प्रजा उपावरो हविश्वास्त्वां प्रजा उपावरोहन्तु शृणोत्वग्निः समिधाहवं मे शृण्वन्त्वापोऽधिगणाश्च देवीः श्रोताग्रावाणो विदुःखो न यज्ञग्ं शृणोतु देवाः सविताहवं मे स्वाहा देवीरापो अपान्नपाद्यो। व ऊर्मिरेह वीक्ष्य इन्द्रियावान्मदिन्तमाः तन्देवेभ्यो देवत्रा दत्तशुक्रपेभ्यो जेखां भागस्थ स्वाहा। कारे क्षीरसि समुद्रस्य त्वा क्षित्या उन्नयामि। सजातो समापो अद्भिरग्मत समोखधीभिरो खधीः जमग्ने पृत्सुमर्त्यमवाब्वाजे खुजञ्जुनाः सजन्ता शश्वतीरिखाः स्वाहा। देवस्य त्वा सवितुः प्रसवेश्विनोर्बाहुभ्यां पूष्णो हस्ताभ्याम् आददेरावासि गभीरमिममध्वरं क्रेधीन्द्राय सुखुतमम् उत्तमेन पविनोर्जस्वन्तं मधुमन्तं पयस्वन्तं निग्राभ्यास्थदेवश्रुतस्तर्पयतमा मनो मे तर्पयत वाचं मे तर्पयत प्राणं मे तर्पयत चक्षुर्मे तर्पयत श्रोत्रं मे तर्पयतात्मानं मे तर्पयत प्रजां मे तर्पयत पशून् मे तर्पयत गणान् मे तर्पयत गणा मे माद्वित्रेखन्न। इन्द्रायत्वा वसुमते रुद्रवत इन्द्रायत्वा दित्यवत इन्द्रायत्वा भीमातिघ्ने श्येनायत्वा सोमभृतेऽग्नये त्वा रायस्पोखदे दत्ते सोमदिविज्योतिर्जत्पृथिव्याञ्जदूरावन्तरिक्षे तेनास्मै जजमानायोरुराये कृध्यधिदात्रे वोचाः श्वात्रास्थवृत्रतुरो राधो गूर्ता अमृतस्य पत्नीः ता देवीर्देवत्रे मञ्जन्यन्नयतो बहूताः सोमस्य पिबत माभेर्मासं विक्था ऊर्जन्धत्वधिखणे वीड्वि सति वीडयेथामूर्जन्दधाथां पाप्माहतो न सोमाः अम्बनिक्परसमरि प्रागपागुदगधराक् सर्वतस्त्वा दिश आधावन्तु अम्बनिक्परसमरिर्विदां त्वमङ्गप्रशगुंसिको देवाः शविष्ठमर्त्यं न त्वदन्यो मघवन्नस्ति मर्डितेन्द्रब्रवीमि ते वचाः। हरिः ॐ वाचस्पतये।